प्रथमम् शैलपुत्रीति द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रिश्च महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्नेतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तो शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयाताः शरणम् गताः न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापतन्तस्य पश्यामि शोकदुःखभयम् हि यैस्तु भक्त्या श्रुता नूनम् तेषाम् सिद्धिः प्रजायते प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना